शीलकोमलं भजामि ते पदाम्बुजं लकामिनं स्वदामदम् निकामजामसुन्दरं भवाङ्गनाथमन्दरं प्रफुल्लपङ्कजोचनं मदाधिदेशमोचनं प्रलम्बबाहुविक्रमं प्रभो प्रमेयवैभवं निषङ्गचापशायकं धरं त्रिलोकनायकं दिनेशमन्मंसमण्डलं महेशचापखण्डनं मुनीन्द्रसन्तरञ्जनं सुरारिवृन्दभञ्जनं मनोजमैरिवन्दितम् अजादिदेवसेवितं विशुद्धबोधविग्रहं समस्तदूषणामहं नमामि इन्द्रियापतिं शुकाकरं शतां गतिं भजे सशक्तिशानुजं सचीपति प्रयानुजं त्वदङ्घ्रिमूलयेतरा भजन्ते हीनमत्सरा पतन्ते नो भवाण्डे वितर्कबीजसङ्कुले विविक्तवासिनः सदा भजन्ते मुक्तये मुदा निरस्य इन्द्रियादिकं प्रयान्ति ते गतिं त्वकम् त्वमेकमद्भुतं प्रभुं निरीहमीश्वरीं विभुं जगद्गुरुं च शाश्वतं तुरीयमेव केवलम् भजामि भाववल्लभं कुयोगिनं सुदुर्लभं स्वभक्तकल्पपादपं शमं सुषेभ्यमन्वहम् अनूपरूपभूपतिं नतोऽहमुर्विजापतिं प्रसीद मे नमामि ते पदाब्जभक्तिदेहिने पठन्ते स्तवम् इदं नादरेण ते पदं व्रजन्ते नात्र संशयं त्वदीयभक्तिस्नियुतम्